दशकं 65 गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमत साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमघसा शिशिरीकृताशे प्रापूरयो मुरलिकां यमुनावनान्ते सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमाददानाः वेणुप्रणादमुपकर्ण्य कृतार्धभूषाः त्वामागता ननु तथैव विभूषिताभ्यः तायेव संरुचिरे तव लोचनाय हारं नितम्बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देव समागता त्वां हारि त्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोहतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयाधिभारराज्याभिषेकविदये कलशीधरेव काश्चित् गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य देहं विदूय परचित् सुखरूपमेकं त्वाम् आविशन् परमिमाननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गता परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन् अमृतम् अश्रमम् अश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्रवदन करुणावलोक्ये निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्यहर मे पवनेश रोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।